श्रीगुरुभ्यो नमः। श्रीमद्धनुमद्भीममध्वान्तर्गतरामकृष्णवेदव्यासात्मकलक्ष्मीहयग्रीवाय नमः। अथ श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते समुद्रतरणनिश्चयो नाम षष्ठोऽध्यायः। उत्थाप्य चैनमरविन्ददलायताक्षश्चक्राङ्कितेन वरदेन कराम्बुजेन कृत्वा च संविदमनेन नुतोऽस्य चांसं प्रीत्यारुरोह सहसं सह लक्ष्मणेन आरोप्य चांसयुगलं भगवन्तमेनं तस्यानुजं च हनुमान् प्रययौ कपीन्द्रम् सख्यञ्चकारहुतभुक्प्रमुखे च तस्य रामेण शाश्वतनिजार्तिहरेण शीघ्रम् श्रुत्वास्य दुःखमथ देववरः प्रतिज्ञाञ्चक्रे स वालिनिधनाय हरीश्वरोऽपि सीतानुमार्गणकृतेऽथ स वालिनैव क्षिप्तां हि दुन्दुभितनुं समदर्शयच्च वीक्ष्यैव तान्निपतितामथ रामदेवः सोऽङ्गुष्ठमात्रचलनादतिलीलयैव सम्प्रास्य योजनशतेऽथ तयैव चोर्वीं सर्वान् विदार्यदिति जानहनद्रसास्थान् शर्वप्रसादजबलाद्दिति जानवध्यान् सर्वान् निहत्य कुणपेन पुनश्च सख्या भीतेन वालिबलतः कथितः स सप्ततालान् प्रदर्श्यदिति जान् सुदृढाश्च वज्रात् एकैकमेषु स विकम्पयितुं समर्थः पत्राणि लोप्तुमपि तूत्सहतेन शक्तः विश्वक्स्थितान् यदि भवान् प्रतिभेत्स्यतीमानेकेषु तर्हि वालिवधे समर्थः जेतुं चतुर्गुणबलो हि पुमान् प्रभुः स्याद्धन्तुं शताधिकबलोऽतिबलं सुशक्तः तस्मादिमान् हरिहयात्मजबाह्वलोप्यपत्रान् विभिद्य मम संशयमाशु भिन्धि श्रुत्वास्य वाक्यमवमृश्यदिते सुतांस्तान् धातुर्वरादखिलपुंभिरभेद्यरूपान् ब्रह्मत्वमाप्तुमचलन् तपसि प्रवृत्तानेकेषु सपदितान् प्रबिभेद रामः सन्धाय कार्मुकवरे निशिते तु बाणेऽथाकृष्य दक्षिणभुजेन तदा प्रमुक्ते रामेण सत्वरमनन्तबलेन सर्वे चूर्णीकृताः सपदिते तरवोरवेण भित्त्वा च तान् स गिरिकुं भगवत्प्रमुक्तः पातालसप्तकमथात्र च ये त्ववध्याः नाम्नासुराः कुमुदिनोऽब्जजवाक्यरक्षाः सर्वांश्च तानदहदाशु शरः स एकः नैतद्विचित्रममितोरुबलस्य विष्णोर्यत्प्रेरणात् सपवनस्य भवेत्प्रवृत्तिः लोकस्य सप्रकृतिकस्य सरुद्रकालकर्मादिकस्य तदपीदमनन्यसाध्यम् दृष्ट्वा बलं भगवतोऽथ हरीश्वरो सावग्रे निधाय तमगात् पुरमग्रजस्य आश्रुत्य रावमनुजस्य बिलात् स चागादभ्येनमाशु दयिता प्रतिवारितोऽपि तन्मुष्टिभिः प्रतिहतः प्रययावशक्तः सुग्रीव आशु रघुपोऽपि हि धर्ममीक्षन् नैनं जघानविदिताखिललोकचेष्टोऽप्येनं स आहयुधिवान्न मया विविक्तौ सौभ्रात्रमेष यदि वाञ्छति वालिनैव नाहन्निरागसमथाग्रजनिं हनिष्ये दीर्घः सहोदरगतो न भवेद्धि कोपो दीर्घोऽपि कारणमृते विनिवर्तते च कोपः सहोदरजने पुनरन्तकाले प्रायो निवृत्तिमुपगच्छति तापकश्च एकस्य भङ्ग इति नैव झटित्यपास्तदोषो निहन्तुमिह योग्य इति स्म मेने तस्मान्न बन्धुजनगे जनिते विरोधे कार्यो वधस्तदनुबन्धुभिराश्वितीह धर्मं प्रदर्शयितुमेव रवेः सुतस्य भावी न ताप इति विच्चनतं जघान तेनोदितोऽथ सुदृढं पुनरागतेन वज्रोपमं शरममूमुचदिन्द्रसूनौ रामाज्ञयैव लतया रविजे विभक्ते वायोः सुतेन रघुपेण शरे प्रमुक्ते श्रुत्वास्य शब्दमतुलं हृदि तेन विद्ध इन्द्रात्मजो गिरिरिवापतदाशु सन्नः
भक्तो ममैष यदि मामभिपश्यतीह पादौ ध्रुवं मम समेष्यति निर्विचारः योग्यो वधो न हि जनस्य पदानतस्य राज्यार्थिना रविसुतेन वधोर्थितश्च कार्यं ह्यभीष्टमपि तत्प्रणतस्य पूर्वं शस्तो वधो न पदयोः प्रणतस्य चैव तस्माददृश्यतनुरेव निहन्मिशक्रपुत्रं त्वितीह तमदृश्यतया जघान यः प्रेरकः सकललोकबलस्य नित्यं पूर्णाव्ययोच्च बलवीर्यतनुस्वतन्त्रः किं तस्य दृष्टिपथगस्य च वानरोऽयं कर्तेश चापमपि येन पुरा विभग्नम् सन्नेथवालिनि जगाम च तस्य पार्श्वं प्राहैनमार्द्रवचसा यदि वाञ्छसि त्वम् उज्जीवयिष्य इति नैच्छदसौ त्वदग्रे को नाम नेच्छति मृतिं पुरुषोत्तमेति कार्याणि तस्य चरमाणि विधाय पुत्रं त्वग्रे निधाय रविजः कपिराज्य आसीत् रामोऽपि तद्गिरिवरे चतुरोऽथमासान् दृष्ट्वा घनागममुवास सलक्ष्मणोऽसौ अथातिसक्ते क्षितिपे कपीनां प्रविस्मृते रामकृतोपकारे प्रसह्यतं बुद्धिमतां वरिष्ठो रामायघ्रभक्तो हनुमानुवाच न विस्मृतिस्ते रघुवर्यकार्ये कार्या कथञ्चित् स हि नोऽभिपूज्यः न चेत् स्वयं कर्तुमभीष्टमद्यते ध्रुवं बलेनापि हि कारयामि स एव मुक्त्वा हरिराजसन्निधौ द्वीपेषु सप्तस्वपि वानरान् प्रति सम्मेलनायाशु गतीन् स्म वानरान् प्रस्थापयामास समस्तशः प्रभुः हरीश्वराज्ञाप्रणिधानपूर्वकं हनूमता ते प्रहिता हि वानराः समस्तशैलद्रुमषण्डसंस्थितान् हरीन् समादाय तदाभिजग्मुः तदैव रामोऽपि हि भोगसक्तं प्रमत्तमालक्ष्य कपीश्वरं प्रभुः जगादसौमित्रिमिदं वचो मे प्लवङ्गमेषाय वदाशु याहि यदि प्रमत्तोऽसि मदीयकार्येण याम्यहं त्वेन्द्रसुतस्य मार्गम् प्रायस्वकार्ये प्रतिपादिते हि मदोद्धता न प्रतिकर्तुमीशते इतीड्य रामेण समीरिते तदा ययौ स बाणः स धनुः स लक्ष्मणः दृष्ट्वैयैव तन्तेन सहैव तापनिर्भयाद्ययौ रामपदान्तिकं त्वरन् हनूमतः साधुवचोभिराशु प्रसन्नचेतस्य धिपे कपीनां समागते सर्वहरिप्रवीरैः सहैव तं वीक्ष्य ननन्दराघवः ससम्भ्रमन्तं पतितं पदाब्जयोस्त्वरन् समुत्थाप्य समाश्लिषत् प्रभुः स चोपविष्टो जगदीशसन्निधौ तदाज्ञयैवादिशदाशु वानरान् समस्तदिक्षु प्रहितेषु तेन प्रभुर्हनूमन्तमिदं बभाषे न कश्चिदीशस्त्वदृतेऽस्ति साधने समस्तकार्यप्रवरस्य मेऽस्य अतस्त्वमेव प्रतियाहि दक्षिणान् दिशं समादाय मदङ्गुलीयकम् इतीरितोऽसौ पुरुषोत्तमेन ययौ दिशन्तां युवराजयुक्तः समस्तदिक्षु प्रतियापिताहिते हरीश्वराज्ञामुपधार्यमासतः समाययुस्तेऽङ्गदजाम्बवन्मुखाः सुतेन वायोः सहिता न चाययुः समस्तदुर्गप्रवरं दुरासदं विमार्गतां विन्ध्यगिरिं महात्मनां गतः स कालो हरिराडुदीरितः समासदंश्चाथ बिलं महाद्भुतम् कृतं मयेनातिविचित्रमुत्तमं समीक्ष्य तत्तार उवाच चाङ्गदम् वयन्न यामो हरिराजसन्निधिं विलङ्घितो नः समयो यतोऽस्य दुरासदोऽसावति चण्डशासनो हनिष्यति त्वामपि किं मदादिकान् अगम्यमेतद्बिलमाप्यतत्सुखं वसाम सर्वे किमसाविहाचरेत् न चैव रामेण स लक्ष्मणेन प्रयोजनं नो वनचारिणां सदा न चेह नः पीडयितुं स च क्षमस्ततो ममेयं सुविनिश्चिता मतिः इतीरितं मातुलवाक्यमाशु स आददे वालिसुतोऽपि सादरम् उवाच वाक्यञ्चननो हरीश्वरः क्षमी भवेल्लङ्घितशासनानाम्
राज्यार्थिना येन हि घातितोऽग्रजो हृताश्च दाराः सुनृशंसकेन स नः कथं रक्षति शासनातिगान् निराश्रयान् दुर्बलकान् बले स्थितः इतीरिते शक्रसुतात्मजेन तथेति चोचुः सहजाम्बवन्मुखाः सर्वेऽपि तेषामथ चैकमत्यं दृष्ट्वा हनूमानिदमाबभाषे विज्ञातमेतद्धि मयाङ्गदस्य राज्याय ताराभिहितं हि वाक्यम् साध्यन्न चैतन्न हि वायुसूनो रामप्रतीपं वचनं सहेत न चाहमाक्रष्टुमुपायतोऽपि शक्यः कथञ्चित् सकलैः समेतैः सन्मार्गतो नैव हि राघवस्य दुरन्तशक्तेर्बिलमप्रधृष्यम् वचो ममैतद्यदि चादरेण ग्राह्यं भवेद्वस्तदतिप्रियं मे न चेद्बलादप्यनये प्रवृत्तान् प्रशास्य सन्मार्गगतान् करोमि इतीरितं तत्पवनात्मजस्य श्रुत्वातिभीता धृतमूकभावाः सर्वेऽनुजग्मुस्तमथाद्रिमुख्यं माहेन्द्रमासे दुरगाधबोधाः निरीक्ष्यते सागरमप्रधृष्यमपारमेयं सहसा विषण्णाः दृढन्निराशाश्च मतिं हि दध्रुः प्रायोपवेशाय तथा च चक्रुः प्रायोपविष्टाश्च कथां वदन्तो रामस्य संसारविमुक्तिदातुः जटायुषः पातनमूचिरे तत्सम्पाति नाम्नः श्रवणं जगाम तस्याग्रजो सावरुणस्य सूनुः सूर्यस्य बिम्बं सहतेन यातः जवं परीक्षन्नथ तं सुतप्तं गुप्त्वा पतत्रक्षयमाप्यचापतत् सदग्धपक्षः सवितृप्रतापाच्छ्रुत्वैव रामस्य कथां सपक्षः भूत्वा पुनश्चाशुमृतिं जटायुषः शुश्राव पृष्ट्वा पुनरेव सम्यक् स रावणस्याथ गतिं सुतोक्तान् निवेद्य दृष्ट्वा जनकात्मजाकृतिं स्वयं तथा शोकवने निषण्णामवोचदेभ्यो हरिपुङ्गवेभ्यः ततस्तु ते ब्रह्मसुतेन पृष्टान्यवेदयन्नात्मबलं पृथक् पृथक् दशैव चारभ्य दशोत्तरस्य क्रमात् पथो योजनतोऽभियाने सनीलमैन्दद्विविधाः सताराः सर्वेऽप्यशीत्याः परतो न शक्ताः गन्तुं यदाथात्मबलं स जाम्बवान् जगाद तस्मात् पुनरष्टमांशम् बलेर्यदा विष्णुरवापलोकां स्त्रिभिः क्रमैर्नन्दिरवं प्रकुर्वता तदा मया भ्रान्तमिदं जगत्त्रयं सवेदनं जानुममासमेरुतः अतो जवो मे न हि पूर्वसम्मितः पुरा त्वहं षण्णवतिप्लवोऽस्मि ततः कुमारोऽङ्गद आह चास्माच्छतं प्लवेयन्न ततोऽभिजाने आपूरिते तैः सकलैः शतस्य गमागमे शत्रुबलं च वीक्ष्य सुदुर्गमत्वं च निशाचरेश पुर्याः स धातुः सुत आबभाषे अयं हि गृध्रः शतयोजनं गिरिं त्रिकूटमाहेत उतात्र विघ्नाः भवेयुरन्येऽपि ततो हनूमानेकः समर्थो न परोऽस्ति कश्चित् उक्त्वा स इत्थं पुनराहसूनुं प्राणस्य निस्सीमबलं प्रकाशयन् त्वमेक एवात्र परं समर्थः कुरुष्व चैतत्परिपाहि वानरान् इतीरितोऽसौ हनुमान् निजेप्सितं तेषामशक्तिं प्रकटां विधाय अवर्धताशु प्रविचिन्त्य रामं सुपूर्णशक्तिं चरितोस्तदाज्ञाम् इति श्रीमदानन्दतीर्थभगवत्पादाचार्यविरचिते श्रीमन्महाभारततात्पर्यनिर्णये श्रीरामचरिते समुद्रतरणनिश्चयो नाम षष्ठोऽध्यायः। श्रीमध्वेषार्पणमस्तु।